श्री जम्बूपुरनिवास श्रीनिवास स्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। श्रीनिवासाय महते पुरुषाय नमो नमः। यतः सर्वमिदम् जातम् स्थितमन्ते प्रलीयते। श्रीनिवासाय महते पुरुषाय नमो नमः। यतः सर्वमिदम् जातम् स्थितमन्ते प्रलीयते। सरसि सरसिजार्थम् न्यस्तपादे गजेन्द्रे ग्रसति महति नक्रे घुष्यमाणे निदाने। सपदि गरुडवेगात् यस्तमेत्याभ्यरक्षत स हरिरवितुमस्मान् जम्बुधाम्न्या विरासीत्। स हरिरुरसि लक्ष्मीम् हस्तयोः शङ्खचक्रे करमधिकटिवामम् दक्षिणे दानमुद्राम्। तदधिकमनोज्ञस्त्रातुमद्यापि तिष्ठन् भवशरणमिहेति प्रार्थनाम् प्रेक्षितेनः। तदुषसि निजतल्पादुत्थितैराशु सर्वैः सरसि विहितसान्ध्यैरालयम् तस्य गत्वा। परिगतिनतिपूर्वम् प्रार्थ्यताम् तत्तदिष्टम् तदनु स वितरेद्वः सर्वमिष्टम् वदान्यः। सकृदुदितमेतद्हृद्यपद्यत्रयम् यः पठति स शमिताद्यस्त्यक्तरागस्त्रिवर्गे। स्वकृतसुकृतभूम्ना साभिलाषोपवर्गे परमपुरुषभक्त्या प्राप्नुयात् ब्रह्मलोकम्। इति महदुपसत्या जातयात् तत्त्वमत्या परमहितमवोचत् सङ्ग्रहम् देवनाथः। स्वमहिमकथनेनानेन सर्वान्तरात्मा विमलगुणपयोधिः प्रीयताम् श्रीनिवासः। इति महदुपसत्या जातयात् तत्त्वमत्या परमहितमवोचत् सङ्ग्रहम् देवनाथः। स्वमहिमकथनेनानेन सर्वान्तरात्मा विमलगुणपयोधिः प्रीयताम् श्रीनिवासः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।